मंगलम भगवान शंभो मंगलम भगवध्वजा मंगलम पार्वतीनाथा मंगलाय नमो नमः। ओम केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः। हस्तो वृक्षालयः गोविंदाय नमो नमः। पवित्रो वावस्थांगदोषाय स्मरे पुंडरीकाक्षंसाय अभ्यन्तरस्वे पुंडरीकाक्ष पुनादो पुंडरीकाक्ष पुनादो पुनाद पुंडरीकाक्षः गुरुमो देवता जनोकरणेम्यो पृथ्वीदयालोकादेवेदं मृणादादिन्द्राय मान्द्रेवे पवित्रं पुरुषासनं उदकेलिमाक्षे मातोडमोदने लावते जामुण्डे जामराजने दक्षदोषमहाकाय कल्पान्तदहनो ममां भैरवाय नमः स्वभ्यां ज्ञानदातमरसे गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। शान्ते व्रतवे शान्तिरापः शान्तिरोगतयः शान्तिः वनवदयः शान्तिर्भुवे देवाः शान्तिर्ब्रह्म शान्तिः शान्तिरेव शान्तिः रामा शान्तिरेधीजतो यतः समीयते ततो नो अभयं कुरु धन्नः कुरु प्रजाभ्यो भयन्नः मद्भ्यः श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः, वाणीहिरण्यगर्भाभ्यां नमः, सुदेवरन्दराभ्यां नमः, मातापितृगुणेभ्यो नमः, विदेवताभ्यो नमः, रामदेवताभ्यो नमः, वासुदेवताभ्यो नमः, द्रवेभ्यो देवेभ्यो नमः, द्रवेभ्यो ब्राह्मणेभ्यो नमः, एतत्कर्मप्रधानदेवताभ्यो नमः, महामृत्युञ्जयदेवाय नमः। श्रीमन्महागणाधिपतये नमः। विश्वेदम्मादं दण्डं दण्डपाणं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सर्वकारे सर्वदा विनायकं गुरुं भानु ब्रह्म विष्णु महेश्वरः सरस्वती प्रणम्यादौ सर्वकामादित्यये सत्यवद्वेदाय श्रीमन्महागणाधिपतये नमः। विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। श्रीगुरुवामृतस्यादिशूराज्ञा प्रवर्तमानस्य अद्य श्रीविष्णुन्नीरतिपराधे विद्युपदे श्रीचेतवारागल्पे वैवसोदरमन्दिरे शाविभूतमे कुलुगेवं जरणे पूर्वोगे वाक्मध्ये जम्बुद्वीपे आर्यावर्तैकदेशान्तर्गतं वाराणसीक्षेत्रेयान्मदेवाजं गौरीमुखे कण्ठपुरायुधे भागीरथ्याः विष्णुवे देवे पूर्वेवतावतारे ब्रह्मवादिषष्ठि संवत्सराणां मध्ये पिङ्गलनाम्नि संवत्सरे श्रीसूर्यदक्षिणायने महामान्द्रमासोत्तरे मासे गुरुपवित्रमासे श्रावणमासे शुभेः शुक्ले पक्षे तृतीयायां वासरोऽद्या सौम्यवादनान्तायाम् एवं ग्रहगुणगणनिष्ठायां सुप्तौत्तरः भारद्वाजगोत्रोत्पन्नस्य सूर्यकान्तं नामधेयस्य कुटुम्बस्य त्रिवारस्य गोत्रोत्पन्नस्य नूतिजनाथनामधेयस्य नूतीनागालक्ष्मीनाम्याः कुटुम्बस्य त्रिवारस्य वाधूसगोत्रोत्पन्नस्य निष्ठासूर्यप्रकाशनामधेयस्य विदुलनागेश्वरराव विजयसुब्रह्मण्यं नामधेयस्य विदुला वेङ्कटासप्तविश्वनाथा शर्मानामधेयस्य विदुला वेङ्कटासप्तमीनाग्रनाम्न्याः कुटुम्बस्य त्रिवारस्य कृष्णसागोत्रोत्पन्नस्य पद्मजा जित्कवीनां देयस्य कुटुम्बस्य त्रिवारस्य श्रीवत्सगोत्रोत्पन्नस्य राघवा रावणां देयस्य कुटुम्बस्य त्रिवारस्य कश्यपासगोत्रोत्पन्नस्य केवी अनन्तनागनां देयस्य कुटुम्बस्य त्रिवारस्य अश्वासागोत्रोत्पन्नस्य केवी बलराम कृष्णरामनां देयस्य कुटुम्बस्य त्रिवारस्य भारद्वाजगोत्रोत्पन्नस्य एलप्रगणाफणिभूषणनां देयस्य एलप्रगणाशिवनागावल्लीनाम्न्याः एलप्रगणासन्मुखादाय सात्विकनां देयस्य एलप्रगणासन्मुखादाय श्रीनिधि नाम्न्याः कुटुम्बस्य त्रिवारस्य गोत्रोत्पन्नस्य नूति विश्वनाथं नामधेयस्य मीनाक्षी नाम्न्याः सुवीक्षिता नाम्न्याः दक्षिता नाम्न्याः पुष्पती नाम्न्याः कुटुम्बस्य त्रिवारस्य शवगोत्रोत्पन्नस्य दिलीपकुमार नीलाघेनामधेयस्य गोकुलाम्बा फणीनाम्न्याः श्रीमणिकण्ठसोमनाथ सङ्गीतनामधेयस्य सौन्दर्यनाम्न्याः ईश्वरतार्थनामधेयस्य कुटुम्बस्य त्रिवारस्य वेङ्कटेश्वरा रावनामधेयस्य कुटुम्बस्य त्रिवारस्य भारद्वाजगोत्रोत्पन्नस्य वेङ्कटेश्वर रावनामधेयस्य वेङ्कटा विजयलक्ष्मीनागा पावनीनाम्न्याः वेङ्कटासूरीनारायणनागा सायीनाम्न्याः कुटुम्बस्य त्रिवारस्य
कौण्डिन्यस्य गोत्रोत्पन्नस्य वेङ्कटसीतारामशास्त्रीनाम्नेयस्य दुर्गानाम्न्याः दुर्गमस्य द्विवारस्य हरितगोत्रोत्पन्नस्य श्रीनिवासनाम्नेयस्य धनुर्गड्डा विजयदुर्गेश्वरीनाम्न्याः दुर्गमस्य द्विवारस्य हरितगोत्रोत्पन्नस्य फले पूर्णधय्या राजलक्ष्मीनाम्न्याः फले पूर्वीणसनमानकुमाराम्न्याः ऋषिकेशनाम्नेयस्य विश्वेशनाम्नेयस्य दुर्गमस्य द्विवारस्य कौण्डिन्यस्य गोत्रोत्पन्नस्य पुण्यप्रहलादनाम्नेयस्य दुर्गमस्य द्विवारस्य संस्कृतगोत्रोत्पन्नस्य वायुशिवप्रसादनाम्नेयस्य दुर्गमस्य द्विवारस्य कौशिकगोत्रोत्पन्नस्य बुधेनावीरभद्रं नाम्नेयस्य दुर्गमस्य सपरिवारस्य कौशिकगोत्रोत्पन्नस्य शकुन्तलानाम्न्याः वेङ्कटेश्वरनाम्न्याः हेमाबिन्दुनाम्न्याः वर्षानाम्न्याः रेवन्तकुमारनाम्नेयस्य दुर्गमस्य द्विवारस्य रथेतरगोत्रोत्पन्नस्य रामसुब्रह्मण्यं गोत्रनाम्न्याः नामधेयस्य प्रणतिनाम्न्याः श्रीतनकं नाम्न्याः कुटुम्बस्य द्विवारस्य गार्गेयसगोत्रोत्पन्नस्य नीनाके नाम्न्याः कुटुम्बस्य द्विवारस्य भारतगोत्रोत्पन्नस्य पर्वतं त्रिविक्रमराव सुभद्रलानाम्न्याः कुटुम्बस्य द्विवारस्य पराशरगोत्रोत्पन्नस्य जामशिवा रावनामधेयस्य हेमलतानाम्न्याः मल्लिकाम्बरनाम्निका नाम्न्याः कुटुम्बस्य द्विवारस्य वसिष्ठगोत्रोत्पन्नस्य फणिराजशेखरनामधेयस्य नलिनीनाम्न्याः श्रीवत्सनामधेयस्य कुटुम्बस्य द्विवारस्य वसिष्ठगोत्रोत्पन्नस्य नागेन्द्रभूषणानाम्न्याः सुभद्रलानाम्न्याः जागेशनामधेयस्य कुटुम्बस्य द्विवारस्य गौतमगोत्रोत्पन्नस्य वेङ्कटेश्वरनामधेयस्य कविताराणीनाम्न्याः सुनीनाम्न्याः कुटुम्बस्य द्विवारस्य आत्रेयसा गोत्रोत्पन्नस्य चिदानन्दमार्कण्डेयशास्त्रीनामधेयस्य सीतानाम्न्याः कुटुम्बस्य द्विवारस्य हरितगोत्रोत्पन्नस्य सत्यनारायणमूर्तीनामधेयस्य सावित्रीनाम्न्याः कुटुम्बस्य द्विवारस्य श्रीवत्सगोत्रोत्पन्नस्य सुब्रह्मण्यं नामधेयस्य श्रीवल्लीनाम्न्याः कुटुम्बस्य द्विवारस्य कश्यपगोत्रोत्पन्नस्य वेङ्कटाभणिभूषणनामधेयस्य इन्द्रादेवीनाम्न्याः कुटुम्बस्य द्विवारस्य जयलला गोत्रोत्पन्नस्य सुरेशनामधेयस्य वार्गुलीनाम्न्याः निहालनामधेयस्य बृहस्पतीनाम्न्याः कुटुम्बस्य द्विवारस्य हरितगोत्रोत्पन्नस्य तेजोर्मूर्तुला कमलानाम्न्याः प्रभाकरनामधेयस्य कुटुम्बस्य द्विवारस्य श्रीवत्सगोत्रोत्पन्नस्य डगलसगडेनियलकुमारसिंहनामधेयस्य नागाकौमुदीनाम्न्याः कुटुम्बस्य द्विवारस्य कश्यपगोत्रोत्पन्नस्य श्रीनिवासनामधेयस्य लक्ष्मीकामेश्वरीनाम्न्याः कुटुम्बस्य द्विवारस्य कश्यपगोत्रोत्पन्नस्य मुकुटराजयदेवनामधेयस्य मुकुटलक्ष्मीनाम्न्याः कुटुम्बस्य द्विवारस्य गोत्रोत्पन्नस्य कोण्डलपल्लीयनगानाम्न्याः श्रीहर्षनाम्न्याः सायन्तिनाम्न्याः कुटुम्बस्य द्विवारस्य कौस्तुभगोत्रोत्पन्नस्य वाराणसी सीतारामम्मानाम्न्याः कुटुम्बस्य द्विवारस्य भारतीयगोत्रोत्पन्नस्य एं वेङ्कटेश्वरनामधेयस्य एं गीतानाम्न्याः कुटुम्बस्य द्विवारस्य भारद्वाजगोत्रोत्पन्नस्य भारद्वाजनामधेयस्य कुटुम्बस्य द्विवारस्य हर्षगोत्रोत्पन्नस्य मणिधारणानाम्न्याः कुटुम्बस्य द्विवारस्य हरितगोत्रोत्पन्नस्य विकर्माकुमारनामधेयस्य वाणीनाम्न्याः कुटुम्बस्य द्विवारस्य श्रीवत्सगोत्रोत्पन्नस्य सुब्रह्मण्यं प्रसादनामधेयस्य ललितानाम्न्याः कुटुम्बस्य द्विवारस्य कौण्डिन्यगोत्रोत्पन्नस्य प्रसादरावनामधेयस्य रुक्मिणीनाम्न्याः कुटुम्बस्य द्विवारस्य पुष्पालानगोत्रोत्पन्नस्य के वेङ्कटसुब्रह्मण्यं नामधेयस्य वेङ्कटवरलक्ष्मीनाम्न्याः कुटुम्बस्य द्विवारस्य गजपालनागोत्रोत्पन्नस्य के हेमाशिल्पारेड्डीनाम्न्याः कुटुम्बस्य द्विवारस्य चन्द्रपालगोत्रोत्पन्नस्य वायुसुरेशनामधेयस्य हरितानाम्न्याः कुन्दनालक्ष्मीनाम्न्याः कुटुम्बस्य द्विवारस्य वेदेन्द्रगोत्रोत्पन्नस्य ये वेङ्कटसुब्रह्मण्यनामधेयस्य नागभूषणम्मानाम्न्याः सकुटुम्बस्य द्विवारस्य गोत्रोत्पन्नस्य नारायणानाम्न्याः विजयानिर्मलानाम्न्याः कुटुम्बस्य द्विवारस्य नेत्रलागोत्रोत्पन्नस्य वायुबाबुनामधेयस्य शैलजानाम्न्याः कुटुम्बस्य द्विवारस्य चेतपुत्रैलागोत्रोत्पन्नस्य वायुश्रीनिवासनामधेयस्य भाग्यलक्ष्मीनाम्न्याः कुटुम्बस्य द्विवारस्य चेतपुत्रैलागोत्रोत्पन्नस्य वायुश्री कोण्डास्वामी नायडूनामधेयस्य दुर्गासनाम्नाम्न्याः कुटुम्बस्य
पन्नस्यायं मधुसूदनराव नामधेयस्यादग्र स्वर्णावसुरानाम्याः कुटुम्बस्यादिवास्या गालागोत्रोत्पन्नस्यायं सुब्रह्मण्यं नामधेयस्यादग्रस्वादानाम्याः कुटुम्बस्यादिवारस्या मतेरलागोत्रोत्पन्नस्यापि विष्णुवर्धन नामधेयस्यादग्रस्यादिवारस्या सपरिवारस्या डोमरलागोत्रोत्पन्नस्यापि मधुसूदनराव नामधेयस्यादग्रस्याम्याः कुटुम्बस्यादिवारस्या गोत्रोत्पन्नस्या मधुकुमारनामधेयस्या नित्यानाम्याः कुटुम्बस्यादिवारस्या गोत्रोत्पन्नस्या ये संगामणि नाम्याः कुटुम्बस्यादिवारस्या जम्बूमार्गी गोत्रोत्पन्नस्या भीमराजनामधेयस्या मणिकण्ठनामधेयस्या कुटुम्बस्यादिवारस्या विष्णुगोत्रोत्पन्नस्यापि राजकुमार विघ्नेश्वर नामधेयस्या प्रसन्नानाम्याः कुटुम्बस्यादिवारस्या माङ्गल्या गोत्रोत्पन्नस्या येन सिंहामूर्तिनाम्याः नामधेयस्या लक्ष्मी प्रसन्नानाम्याः कुटुम्बस्यादिवारस्या येपल्लला गोत्रोत्पन्नस्या येन हेमलताराव नामधेयस्या वालेप्रियानाम्याः कुटुम्बस्यादिवारस्या कशुप्रसा गोत्रोत्पन्नस्या मधिराजो श्रीनिवासहरि प्रसाद नामधेयस्या कुटुम्बस्यादिवारस्या कुञ्जस्या गोत्रोत्पन्नस्या अल्लूरु श्रीराममूर्ति नामधेयस्या मंजुला नाम्याः मनोज नामधेयस्या कुटुम्बस्यादिवारस्या अयोध्यासा गोत्रोत्पन्नस्या गाजुलाप्रसाद नामधेयस्या बीसी अनुरिया नाम्याः षण्मुखा साईकिरण नामधेयस्या यामिनी नाम्याः दुर्गाप्रसाद नामधेयस्या विष्णुप्रिया नाम्याः कुटुम्बस्यादिवारस्या सुपर्णसा गोत्रोत्पन्नस्या श्रीनिवासाचार्य नामधेयस्या पद्मावती नाम्याः साईहंसा नाम्याः गुणाश्री नाम्याः वेदाधीश्वर नामधेयस्या कुटुम्बस्यादिवारस्या भारद्वाजा गोत्रोत्पन्नस्या मचीरजु वेङ्कटाजो लक्ष्मी नाम्याः पारावय श्रीनिवास नामधेयस्या सरस्वती देवी नाम्याः जितेन्द्र सौरभ नामधेयस्या चतुर स्वक्षा नाम्याः कुटुम्बस्या सविवारस्या श्रीवत्स गोत्रोत्पन्नस्या गुडलूरी कल्याणरामूर्ति नाम्याः वेङ्कटानागा सत्या नाम्याः सुसारणा नाम्याः जयन्ती नाम्याः कुटुम्बस्यादिवारस्या बालुदासा गोत्रोत्पन्नस्या कुमार नामधेयस्या मृगलाना रानी नाम्याः कुटुम्बस्यादिवारस्या स्वालयाणा गोत्रोत्पन्नस्या श्रीकारं रामा कृष्णा नामधेयस्या संयुक्ता नाम्याः श्रेष्ठा नाम्याः श्रेयांस नामधेयस्या कुटुम्बस्यादिवारस्या वस्पुषा गोत्रोत्पन्नस्या पनुमारथेवंसवर्धन नामधेयस्या संध्यारानी नाम्याः ईशानद्वैक नामधेयस्या शिवानव्य नामधेयस्या कुटुम्बस्यादिवारस्या श्रीवत्स गोत्रोत्पन्नस्या तनिगिराला श्रेया कीर्ति नाम्याः तनिगिराला आरती सुदर्शना नाम्याः तनिगिराला निखिलेश नामधेयस्या कुटुम्बस्यादिवारस्या कश्यपसा गोत्रोत्पन्नस्या संगम कुमार नामधेयस्या निश्चला नाम्याः कुटुम्बस्यादिवारस्या कौशिक गोत्रोत्पन्नस्या मेढुदी जयभास्कर नामधेयस्या गायत्री नाम्याः कुटुम्बस्यादिवारस्या नागेशी गोत्रोत्पन्नस्या तेजस नामधेयस्या हेमा ललिता भवानी नाम्याः कुटुम्बस्यादिवारस्या कश्यपसा गोत्रोत्पन्नस्या संतोषादित्य नामधेयस्या सुशीला नाम्याः कुटुम्बस्यादिवारस्या वेण्णा कुला गोत्रोत्पन्नस्या विजयलक्ष्मी नाम्याः कुटुम्बस्यादिवारस्या पुष्पला चंद्रशेखर नामधेयस्या निर्मला चंद्रशेखर नाम्याः कुटुम्बस्यादिवारस्या श्रुति स्मृति प्राणोक्त पुण्यफल प्राप्त्यर्थं कायिक वाचिक मानसिक सांसारिक ज्ञाता अज्ञात चतुर्विध पुरुषार्थ द्वारा श्री परमेश्वर प्रीत्यर्थं कृपा प्रसाद लाभार्थं शरीरे उत्पन्ना दिव्यादि जरा पीड़ा मृत्यु परिहार द्वारा अप्राप्त लक्ष्मी प्राप्त्यर्थं प्राप्त लक्ष्म्याः चिरकाल संरक्षण पूर्वक सर्वत्र यश लाभ कीर्ति शत्रु पराजयार्थं आयु आरोग्य ऐश्वर्यादि अभिवृद्ध्यर्थं सकल कामना संसिद्ध्यर्थं नवग्रहादि देवतानुकूलता सिद्ध्यर्थं महामृत्युंजय देवता कृपा प्रसाद सिद्ध्यर्थं महाकालेश्वर देवता कृपा प्रसाद सिद्ध्यर्थं अद्य श्रावण मास निमित्तं रुद्राभिषेक अहं करिष्ये रुद्रादौ सिद्ध्यर्थं महागणपति स्मरणं च करिष्ये ओम मा गणानान्त्वा गणपतिको हवामहे प्रियाणान्त्वा प्रियोदको हवामहे निधेनान्त्वा निधोदको हवामहे पदो मा आमयानि कृतमातमयानि कृतं मा अम्बे अम्बिके अम्बालिके नमाने जगदनासे जगकाम्बीरवादिनीं मा श्रीमन्मा गणाधिपते महादेवो जारार्धेनन्तानन्तो नमस्कारान् नमस्करोमि देव ओम मानवसे प्रथमन्यवौदो देवके नमः भाव्यामुदते नमः जाते हृदयवादमोरघोरा पापकायिनी दयान्तसर्वाजन्तमया गिरिजन्ता
विदामले अंदाते व्रगते विवाहे दांगुरुमाय गुंजे गुरुवंशदा दिवेन वदात्मा करिदाका वदामते तदाना द्रोमिदिगतं गोषमना अतदा देवोदयंका मेघाय दर्वाञ्जं मयन्द्रवास्यजातुधान्नो दराते पराधवा अदो ददाम्रो अर्णोदुरो दमङ्गलः तेजैन कोणद्राविदोषिता अदो मैकाकुवेन्दीमहे अदो मतिमतिनीरगी भोविलोहिता वैनं गोपादरन्नद्रम्राजादोमृयादिना नमोदनेलवेवाय दाक्षाय मेढुके अदो देवस्वानो अन्धेभ्यो वरन्नमः राज्योजामाधातदेयदैकवः परातापतभोपमाभियन्धनो कवर्धिनो विशल्यो बाणवामुदाहने धन्यदयायिकवः वरदरि गङ्गते बभूवते तनः तया सानुसक्षं त्वया वरपुजा परिदेतं मनो हेतुसाग्नमदुषदादो देवदसमाने ध्वन्निते धम्मा अभक्तिरनुमोदाद्राक्षिते कुतेन दैत्यशल्यानामुखाशिवो नः नवदायुधाय नारदाष्णवे वाघ्यामुदते नमो भाव्यान्दवदङ्गणे भानो मान्दवमानो सुगम्मानो क्षन्तमुदमानो क्षितम्मानो भरे पितरं मोदमातरं मानः व्या सर्वोर्धरेणिका मानसो केतनहे मानः युगमानो गोकुमानो श्रेपुरेणिका मानो वीरान्द्रवामिनो पदेने स्कन्दः अपागुरुसंवदशको सूर्ये चन्द्रको यमायमा अपागुरुजोरसंभो गृणामतं वयां गृहे दोषेन्द्रात्वादिसङ्गृणाम्ये गतेजोलुट यतवा दुष्टतमं नमः संभवाय तमयोगमाय नमः शङ्कराय तमस्कराय नमः शिवतराय च विश्वेश्वराय नमः शुद्धोदकृष्णानं समर्पयामि शुद्धोदकृष्णानान्ते शुद्ध आचमनीयं जलं समर्पयामि ॐ स्वां मानवसेवतामन्यमोरिगवे नमः भाव्यामुदते नमः जादेवदेवादनोरघोरा पापगायने दयानधनवाजन्तमयाकरिजन्दानजापते दामे गोङ्गरिजन्दादेव्रगतवे शिवाकरिदाङ्कुरमाय गुंजे गुरुगणकथादिवे नमददात्वाकरिदाख्यानाद्रोययोषमनाथा देवतां नमोदैभ्यो मेघाय द्रवाञ्जं मया द्रवाददातुधान्योदरादे पराधुवा अदौदताम्रो अरुणोदम्रो मङ्गलादेजैन कोणद्रावितोषा जो वैकात्वेनै मयि अदो वदनेन वेवो विलोहितावदैनं गोपालधरन्नोराजादोमृयादिनानमोदनेन वेवाय साधाग्याय मेडुवे अदो देवस्वानो अन्धेभ्यो परन्नमा प्रमुञ्चान्वस्तुमयोराजोर्जामा जातते दैकवापरातामको वाव्यन्दनो कवर्धनो जल्यो बाणवामुदा भुजङ्गते यादे धर्मे समादे भूपते तनोया साङ्गसब्दमया परिभुजा परिते तन्मनो हेतुसाङ्गणदुषता अदो देकुतुसारे सन्निधे धर्मावचको दाद्राख्यो देकुतेन धृतदल्याना नादाय नमोभाभ्यामुदे नमो भाव्यान्दमने मानो मान्दमतमानो ब्रह्मानक्षन्दमतमानक्षितम्मा मानो भजे वितरमोदमादरमानः भारतोकेतनहे मानः युगमानो गोकुमानो द्वैपुरेलिकाः मानो वीरान्द्रवामिनो पदेरेक्बन्धाय तवामाय नमो हिरण्यवाहमेते नान्यध्यानपदे नमो नमो ऋगेभ्यो ऋगेतेभ्यः वेन्दराजकेमदेवतीनामदे नमो नमो ऋगेतायोगवेदने वृषानामदे नमो नमो रुद्राव्यादिनीनानामदे नमो नमो भवते जगदामदे नमो नमो रुद्रायादरायिणे क्षत्राणामदे नमो नमः सुधायान्देवनानामदे नमो नमो रोहितान्वदे भवते वारिदायोगदीनामदे नमो नमो मन्त्रिणे वाणिजाक्षाणामदे नमो नमो चर्भोगाय क्रन्दे देवतीनामदे नमो नमः क्रन्दायादामदे त्वनामदे नमो नमः सामानान्यादिनाभ्यादिनीनामदे नमो नमो निगङ्गणे विजयरवे वरदरायारण्यानामदे नमो नमो वन्दते परवन्दते सायोनामदे नमो नमो निगङ्गणे पदमुदे स्कराणामदे नमो नमः विहायभ्यो याद्धोमदे नमो नमो श्रीमध्वङ्गञ्जर्ध्वङ्गिन्दानामदे नमः नमोष्णेगणे गिरिजराय पुरुञ्चानामदे नमो नमः देवोद्धातमानवसवो नमो नमः लग्नानेध्यापदानेवसवो नमो नमः यक्षध्वदसवो नमो नमो विषध्वदसवो नमो नमः समध्वजापदसवो नमो नमः दयानेभ्यादेनेभ्यो नमो नमः तिष्ठद्वादसवो नमो नमः तवाभ्यादात्मसवो नमो नमः बलोधरे नमः तुदात्वेनाय नमो दुन्दव्यायदान्नयाय नमो विषयेदाय नमो निगङ्गणे देवकुलदे नमो दीक्षणे कुलेदाय नमः स्वाविदाय नमः व्याजवत्याय नमः काढ्याय नमः कुल्याय नमो नादेयाय वैशन्दाय नमः गोव्याय नमो वीर्याय नमो मेघ्याय वेद्याय नमः वर्घ्याय
अभ्याज अभ्याज नमः वाद्याय रेख्याय नमः वासुदेवाय वासवाय नमः सोमाय दर्शनाय नमः स्तम्भाय दारुणाय नमः संगवे सुभद्रये नमः अभ्याज भीमाय नमः रेवधाय नमः अंद्रे दानीय नमः नमः संभवाय भवाय नमः शंकराय नमः कराय नमः शिवाय नमः वाद्याय वाद्याय नमः वरुणाय रुद्रनाथ नमः अभ्याज विद्याय नमः अभ्याज विज्ञान नमः विद्याय नमः गोदलाय नमः प्रतिनेत्र प्रदय नमः ज्ञान विद्याय नमः प्रज्ञाय गोद्याय नमः आध्याय वरेदाय नमः दादाय नमः नागदयाय नमः लोभयाय नमः परणाय प्रमाणाय नमः गीते प्रगते नमः सभो नमो नमो महाकर्गे भ्यो देवानागुदेभ्यो नमो ईश्वरेभ्यो नमः देव्याय नमः जय नीललोहिता धम्मदानामेका मधुनामा विमारो मोजराय किंजनामदाय नामदाय उदय कुंडले जयराय प्रभरामहे मदे ददा देव दमनं नामे संगनाथ ब्रह्मा जाते ो अवस्त्रामगवस्त्रमेणवस्तोकाय तनयाय मिडा मेढोस्तव शिवो नः स्मनावापरमेक्षाय धन्यधाय कृतं वदानाज्ञातं समय
धवनीय समय वरिष्ठ समय कर्पूरं कर्पूरं पुष्पाणि यदा कालो पुष्पांजलिर्मया दत्ता गृहाण शिवशंकरः स्वर्ण दिव्यदुक्तं दुष्पांजलिं समर्पयामि यानि कानि पापानि निर्मान्तरितानि जातानि सर्वाणि यस्यन्तो प्रदक्षिणापदे पदे पापो पापकर्माहं पापात्मापाशम्भवात्राहि मां प्रायन्तीनाथा सर्वपापा सर्वकष्टा सर्वदुःखा सर्वरोगा हरो हरो नमः सर्वहितार्थाय जगदाधाराय पञ्चाङ्गोऽयं प्रणामस्ते प्रयत्नेन पञ्चाङ्गं पावन्मेत प्रार्थयेत गङ्गाधरङ्गरमणीकलाभङ्गोले निरन्तरगोत्तमां भागं नारायण प्रियपदङ्गपदापारं नारायणसे प्रवदं विश्वनाथं अनेन यथामृतलब्धोपचारद्रव्यैः पूजनपूर्वकरुद्राभिषेककर्मणः तेन श्रीभवानी शङ्करः प्रियन्तान्नमकाले सर्वदेवताः प्रियन्तान्नमः सन्तयजमानस्य कामाः। आज काशी में महाकालेश्वर के पास अभिषेक करने का आप सभी श्रद्धालुओं के साथ में मौका मिला। बोलिए नमः पार्वती पतये हर हर महादेव। आशीर्वाद पूर्णस्तवाद पुनर्ब्रह्माणो वासुने
नवान् वरदाय सुवासदियाः सन्तु जयमानस्य कामाविवृद्धिरस्तु उत्तरोत्तरवृद्धिरस्तु चिन्तकमनोरथसिद्धिरस्तु श्रीकाशी विश्वेश्वर कृपाप्रसादसिद्धिरस्तु महामृत्युञ्जय देवता कृपाप्रसादसिद्धिरस्तु महाकालेश्वर देवता कृपाप्रसादसिद्धिरस्तु